ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्दम् अथ द्वाविंशोऽध्यायः। मैत्रेय उवाच जनेषु प्रगृणत्स्वेवं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनयः चत्वारः सूर्यवर्चसः। तां स्तुत्सिद्धेश्वरान् राजा व्योम्नोऽवतरतोर्चिषा लोकान् पापान् कुर्वत्या सानुगोचष्टलक्षितान् तद्धर्षणोद्गतान् प्राणान् प्रत्यादित्सुर्यिवोत्थितः ससधस्यानुगोवैन्यः इन्द्रियेषु गुणान् इव गौरवाद्यन्त्रितः सभ्यः प्रश्रयानत कन्धरः विधिवत् पूजयाञ्चक्री गृहीताद्यर्हणासनान् तत्पादशौचसलिलैः मार्जितालकबन्धनः तत्र शीलवतां वृत्तम् आचरन्मानयन्निव आटकासनासीनान् स्वधिष्ण्येष्विव पावकान् श्रद्धा संयम संयुक्तः प्रीतः प्रागभवाग्रजान् पृथुरुवाच अगो आचरितं किं मे मङ्गलं मङ्गलायनाः यस्य वो दर्शनं यासीत् दुर्दर्शानां च योगिभिः किं तस्य दुर्लभतरम् इह लोके परत्र च यस्य विप्राः प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटतोऽपि यान् यथा सर्वदृशं सर्व आत्मानं येस्य हेतवः अदनापि ते धन्याः साधवो गृहं येदिनः यद्गृहाहि अर्हवर्याम्बु तृणभूमीश्वरावराः व्यालालयद्रुमा वैतेऽपि अरिक्ता किल सम्पदः यद्गृहास्तीर्थपादीय पादतीर्थविवर्जिताः स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षवः चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्नः कुशलं नाता इन्द्रियार्थार्थवेदिनां व्यसनावापयेतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामेषु नेष्यते कुशला कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भः सुहृदो वस्तपस्विनां पृच्छे भवयेतस्मिन् क्षेमः केनाञ्जसा भवेत् व्यक्तम् आत्मवतामात्मा भगवानात्मभावनः स्वानामनुग्रहायै मां सिद्धरूपी चरत्यजः मैत्रेय उवाच भृतोस्तत्सूक्तमाकर्ण्य सारं सुष्टुमितं मधु स्मयमान इव प्रीत्या कुमारः प्रत्युवाचः सनत्कुमार उवाच साधु पृष्टं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनामतिरीदृशी सङ्गमः खलु साधूनाम् उभयेषां च सम्मतः यत्सम्भाषणः सम्प्रश्नः सर्वेषां वितनोतिशम् अस्येव राजन् भवतो मधुद्विषः पादारविन्दस्य गुणानुवादने ईर्दुरापा विदुनोति नैष्टिकी
कामं कषायं मलमन्तरात्मनः शास्त्रेष्वियानेव सुनिश्चितो नृणां क्षेमस्य सद्र्यग्विमृशेषु हेतुः असङ्गात्मव्यतिरिक्तात्मनि दृढा रतिर्ब्रह्मणि निर्गुणे च याम् सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्तेन्द्रियारामसगोष्ठ्या दृष्णयां तत्सम्मतानामपरिग्रहेण च विविक्तरुच्या परितोषात्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्यचर्यया स्मृत्या मुकुन्दाचरिताग्र्यसीधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतितिक्षया च हरेर्मुहुस्तत्परकर्णपूर गुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गः सदसद्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसारथिः यदा रतिर्ब्रह्मणि नैष्टिकी पुमान् आचार्यवान् ज्ञानविरागरं हसा दहत्यवीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोत्थितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यद्व्यवधानं पुरस्तात् स्वप्नीयता पुरुषस्तद्विनाशे आत्मानम् इन्द्रियार्थं च परं यद्वुभयोरपि सत्याशय उपाधौ वै पुमान् पश्यति नान्यथा निमित्ते सति सर्वत्र जलाधावपि पूरुषः आत्मानश्च परस्यापि विधां पश्यति नान्यथा इन्द्रियैर्विषयाकृष्टैः आक्षिप्तं ध्यायतां मनः चेतनां हरति बुद्धेः स्तम्भस्थोऽयं इव हृदात् भ्रश्यत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशस्मृतिक्षये तद्रोधं कवयः प्राहुः आत्मापह्नवमात्मनः नातः परतरो लोके पुंसस्वार्थव्यतिक्रमः यद्धध्यन्यस्य प्रेयस्त्वम् आत्मनः स्वव्यतिक्रमात् अर्तेन्द्रियार्थाभिध्यानं सर्वार्थापह्नवो नृणां भ्रंशितो ज्ञानविज्ञानाद् येनाविशति मुख्यताम् न कुर्यात् कर्हि चित्सङ्गं तमस्तीव्रं तितीरिषुः धर्मार्थकाममोक्षाणां यदध्यन्तविघातकम् तत्रापि मोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्योऽर्थो यतो नित्यं कृतान्तभयसंयुतः परे वरे च ये भावा गुणौ यतिकराधनो न तेषां विद्यते क्षेमम् ईश विध्वंसिताशिषां तत्त्वं नरेन्द्रजगतामततस्तुषां च देहेन्द्रियासु दिशनात्मभिरावृतानां यः क्षेत्रवित्तपतया हृदि विश्वगाविः प्रत्यक्षकास्ति भगवान् तमवेहि सोऽस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेकविधुतिस्रजिवा हि बुद्धिः तं नित्यमुक्तपरिशुद्धविबुद्धतत्त्वं प्रद्यूढकर्मकलिलप्रकृतिं प्रपद्ये
यत्पादपङ्कजपलाशविलासभक्त्या कर्माश्रयं घ्रतितमुद्घ्रतयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपि रुद्ध स्रोतो घनास्तमरणं भज वासुदेवम् कृच्छ्रो महान् इह भवार्णवमप्लवेषां षड्वर्गनक्रमसुखेन तितीरशन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोढुपं व्यसनमुत्तरदुस्तरार्णम् मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तं नृपः राजोवाच कृतो मे अनुग्रहः पूर्वं हरिणार्तानुकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागताः निष्पादितश्च कात्स्न्येन भगवद्भिर्घृणालुभिः साधुच्चिष्टं हि मे सर्वम् आत्मना सह किं दधे प्राणाधाराः सुता ब्रह्मन् गृहाश्च सपरिच्छदाः राज्यं बलं महीकोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वं एव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं दधाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैर्यीदृशी भगवतो गतिरात्मवाधे एकान्ततो निगमिभिः प्रतिपादिता नः तुष्यन्त्वदभ्रकरुणा स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रम् मैत्रेय उवाच तात्मयोगपतय आदिराजेन पूजिताः शीलं तदीयं शंसन्तः के भुवन्मिषतां नृणां वैन्यस्तु दुर्यो महतां संस्थित्याध्यात्मशिक्षया आप्तकामम् इवात्मानं मेनात्मन्यवस्थितः कर्माणि च यथा कालं यथा देशं यथा फलं यथोचितं यथा वित्तम् अकरोद् ब्रह्मसात्कृतं फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्वानः आत्मानं प्रकृतेः परं गृहेषु वर्तमानोऽपि स साम्राज्यश्रियान्वितः नासज्जतेन्द्रियार्थेषु निरहं मतिरर्कवत् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रान् उत्पादयामास पञ्चार्चिष्यात्मसम्मतान् विजिताश्वं धूम्रकेशं हर्यक्षं द्रविणं वृकं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपीताय जगत्सृष्टेः काले स्वे स्वे अच्युतात्मकः मनोवाग्वृत्तिभिः सौम्यैः गुणैर्संरञ्जयन् प्रजाः राजेत्यदान्नामधेयं सोमराज इवापरः सूर्यवद्विसृजन् गृह्णन् प्रतपंश्च भुवो वसु दुर्दर्शस्तेजसेवाग्निः महेन्द्र इव दुर्जयः तितिक्षया धरित्रीव द्यौरिवाभीष्टदो नृणां वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोधः सत्त्वेनाचलराडिव धर्मराडिव शिक्षायाम् आश्चर्ये हिमवान् इव कुबेर इव कोशाढ्यो गुप्तार्तो वरुणो यतां
मातरेष्वेव सर्वात्मा बलेन सह सौजसा अविषह्यतया देवो भगवान् भूतराडिव कन्धर्प इव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवनॄणां प्रभुत्वे भगवानजः बृहस्पतिर्ब्रह्मवादे आत्मवत्वे स्वयं हरिः भक्त्या गो गुरुविप्रेषु विश्वक्सेनानुवर्तिषु ह्रिया प्रश्रयशीलाभ्याम् आत्मतुल्यः परोध्यमे कीर्त्योर्ध्वगीतया पुंभिः त्रैलोक्ये तत्र तत्रः प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सताम् इव। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते 22. अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।